अथ शुक्लयजुर्वेदीयमन्त्रसंहिता। श्रीगणेशाय नमः। श्रीवेदपुरुषाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुचरणकमलेभ्यो नमः। गणपतिमन्त्रः। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम। आहमजानि गर्भधमा त्वमजासि गर्भधम्। अथ सन्ध्यामन्त्रः। तत्रादौ तिलकमन्त्रः। ॐ सुचक्ष्या अहमक्षीभ्यां भूयासग्ं सुवर्चा मुखेन सुश्रुत्कर्णाभ्यां भूयासम्। भस्मधारणमन्त्रः। त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं यद्देवे कुतिरायुखं तन्नो अस्तु त्रायुखम्। शिखाबन्धनमन्त्रः। ॐ मानस्तोके तनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो बधिर्हविमन्तः सदमित्वा हवामहे। रुद्राक्षमालधारणमन्त्रः। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात्। गायत्रीमन्त्रः। मनसा स्मरेत्। पवित्रीधारणमन्त्रः। पवित्रेस्थो वैष्णव्यो सवितुर्वः प्रसव उत्पुनां यच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपदे पवित्रपूतस्य यत्कामः पुने तच्छकेयम्। मार्जनमन्त्रः। आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतिरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जन यथा जनः। जलावग्रहणमन्त्रः। सुमित्रिया न आप ओखदयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोष्मान् देष्टिजं च वयं दिक्मः। अघमर्षणमन्त्रः। द्रुपदादिव मुमुचानः स्विन्नः स्नातो मलादिव पूतं पवित्रेणे वाज्यमापः सुन्धन्तु मैनसः। ऋतं च सत्यं चाभिद्धा तपसोऽध्यजायत ततो रात्र्यजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्यमिषतो वशि सूर्या चन्द्रमसो धाता यथा पूर्वमकल्पयत्। दिवं च पृथिवीं चान्तरिक्षमथो स्वाहा। उपस्थानमन्त्रः। उद्वयन्तमसस्परि स्वः पश्यन्त उत्तरम् देवं देवतरा सूर्यमगन्मज्योतिरुत्तमम्। उदित्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम्। चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आपराद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्थसुखश्च तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमचरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात्। तेजोषि शुक्रमस्यमृतमसि धाम नामासि प्रियं देवानामुनाधृष्टं देवयजनमसि। सूर्यप्रदक्षिणामन्त्रः। विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् संबाहुभ्यन्धमति सम्पदत्रिर्द्या वा भूमिं जनयन् देव एकः। जपनिवेदनमन्त्रः। देवा गातुविदो गातुं विद्वा गातुमित मनसस्पत इमं देवयज्ञगुस्वाहा वातेधाः। अथ तर्पणमन्त्रः। तत्रादौ पवित्रधारणमन्त्रः। पवित्रेस्थो वैष्णव्यो सवितुर्वः प्रसवत्पुनां यच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपदे पवित्रपूतस्य यत्कामः पुने तच्छकेयम्। विश्वेदेवावनमन्त्रः। विश्वे देवास आगत शृणुतामयिमग्गुं हवम् एदं बर्हिर्निखीदत। विश्वे देवाः शृणुते मग्गुं हवं मे जे अन्तरिक्षे ज उपद्यविष्ट जे अग्निजुहा उत वा जजतरा आसद्यास्मिन् बर्हि किमादयध्वम्। पित्रावहनमन्त्रः। उसन्तस्त्वा निधिमज्जुषन्तः समिधिमहि उसन्नुसत आवह पितॄन्हविखे अत्तवे उदीरतामवर उत्परास उन्मध्यमाः पितरः सोम्यासः असूजयुरवृकार्यतज्ञास्तेनो वन्तु पितरो हवेखु। अङ्गिरसो नः पितरो नवग्वा अथर्वाणो भृगवः सोम्यासः ते खाम्पयग्गुंसुमतो जज्ञानामपि भद्रे सोमनसे स्याम। आयन्तु नः पितरः सोम्यासोऽग्निघ्वाताः पथिभिर्देवयानैः अस्मिन् यज्ञे स्वधया मदन्तो धिब्रुवन्तु ते वन्त्वस्मान्। ऊर्जं वहन्तीरमृतं घृतं पयः कीलालं परिसृतम् स्वधास्थतर्पयत मे पितॄन्। पितृभ्यः स्वधायुभ्यः स्वधा नमः। पितामहेभ्यः स्वधायुभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायुभ्यः स्वधा नमः। अक्षन् पितरो मीमदन्त पितरोति त्रिपन्त पितरः पितरः सुन्धध्वम्। जे चेह पितरो जे च नेहजाश्च विद्मजां उचन प्रविद्म त्वं वेथजति ते जातवेदः स्वधाभिर्जज्ञो सुकृतं जुघस्व। मधुपातार्यतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोखदिः मधुनक्तमुतोखसो मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमाँ अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। नमो वः पितरो रसाय नमो वः पितरः शोखाय नमो वः पितरो जीवाय नमो वः पितरः स्वधायै नमो वः पितरो घोराय नमो वः पितरो मन्यवे नमो वः पितरः पितरो नमो वो गृहन्नः पितरो दत्तसतो वः पितरो देख्मे तद्वः पितरो वासः आधत्त पितरो गर्भं कुमारं पुक्करस्रजम् जथेह पुरुखो सदा। ततोऽर्घ्यमन्त्रः। ब्रह्मज्ञानं प्रथमं पुरस्ताद्दिशीमतः सुरुचोऽव्येन आवह सवज्ञा उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवः। इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य वाग्गुसुरे स्वाहा। नमस्ते रुद्रमन्यव उतोतैखवे नमः बाहुभ्यामुतते नमः। मनसा स्मरेत्। मित्रस्य च रेखाणि धृतो वो देवस्य सानसि द्युम्नं चित्रस्रवस्तमम् इमं मे वरुणश्रुधि हवमद्या च मृडय त्वामवस्युराचके। सूर्यवस्थानमन्त्रो अदृश्यमस्य केतवो वीरस्मयो जनां अनु भ्राजन्तो अग्नयो यथा उपयामगृहीतोऽसि सूर्याय त्वा भ्राजायैखते जोनिः सूर्याय त्वा भ्राजाय सूर्यभ्राजिष्टभ्राजिष्टस्त्वं देवे ख्वसि विराजिष्टोऽहं मनुखेखु भूयासम् हग्गुं सह शुचिखज्वसुरन्तरिक्षसद्धोता वेदिखदतीर्थिर्दुरोणसद दृगद्वरसदृतसद्योमसदब्जा गोजारितजा अद्रिजारितं बृहद। मुखविमार्जनमन्त्रः संवर्चसा पयसा सन्तनुभिरगन्महि मनसा सग्गुं शिवेन तुष्टा सुदत्रो विदधातुरायो नुमाष्टु तन्वो जद्विलिष्टम्। विसर्जनमन्त्रः देवा गातुविदो गातुं विद्वा गातुमित मनस्वत इमं देवजज्ञगुस्वाहा वातेधाः। दिग्रक्षणमन्त्रः रक्षोहणं बलगहनं वैष्णवीमिदमहन्तं बलगमुत्किरामिजं मे निष्ट्योजममात्यो निजघानेदमहन्तं बलगमुत्किरामिजं मे समानो जमसमानो निजघानेदमहन्तं बलगमुत्किरामिजं मे सबन्धुर्जमसबन्धुर्निजघाने दमहन्तं बलगमुत्किरामिजं मे सजातो जमसजातो निजघानोत्कृत्याङ्किरामि। रक्षोहणो वो बलगहनः प्रोक्षामि वैष्णवान् रक्षोहणो वो बलगहनो वनयामि वैष्णवान् रक्षोहणो वो बलगहनो वस्त्रेणामि वैष्णवान् रक्षोहणो वां बलगहना उपदधामि वैष्णवी रक्षोहणो वां बलगहनौ पर्जुहामि वैष्णवी वैष्णवमसि वैष्णवास्थ रक्षसां भागोऽसि निरस्तगुं रक्ष इदमहगुं रक्षोभितिष्ठामीदमहगुं रक्षो बबाध इदमहगुं रक्षोधमन्तमोनयामि। घृतेन द्यावा पृथिवी प्रोणुवाथां वायोव्यस्तोकानामग्निराजस्य व्येतु स्वाहा स्वाहा कृते ऊर्ध्वनवसं मारुतं गच्छदम्। रक्षोह विश्वश्चरिखणिरभियो निमयो हते द्रोणे सदस्थमासदत कृणुखुअपाजः प्रसितिं न पृथिवीं जाहि राजे वामवां इभेन त्रिक्ष्वीमनुप्रसितिं द्रोणानोस्तासि विद्य रक्षसस्तविष्टैः तव भ्रमास आशुया पतन्त्यनुस्पृशदृखदाशो शुचानः तपो गुंख्यगणे जुहा पतंगा न संदितो विसृज विखुअगुल्काः प्रतिस्पशो विसृज तूर्णितमो भवापायुर्विशो अस्या अदब्धः जो नो दूरे अघसगुंसो जो अन्त्यग्ने मागिष्ठे व्यधीरा दधरेखीत उदगने तिष्ठ प्रत्यातनुखुवन्नमितरां ओखधा दिग्महेते जो नो अरादिग्गुं समिधान चकरे नीचातं धक्षदसन्न सुखम् ऊर्ध्वो भव प्रतिविधिया धस्मदा विघ्रेणुक्वदैव्यान्यगने अवस्थिरा तनु हि जातो जो नाञ्जामिमजामिं प्रमृणीहि शत्रुन्न अग्नेष्ट्वा तेजसा साधयामि। अथ शान्तिपाठमन्त्रः। ॐ आनो भद्राः क्रतवो जन्तु विश्वतो दब्धासो अपरीतास उद्भिदः देवानो यथा सदमद्वृधे असन्नपरायुवो रक्षितारो दिवे दिवे। देवानां भदरासु मतिर्जूयतां देवानागुरातिरभिनो निवर्तताम् देवानागुसख्यमुपसेदिमा वयं देवा न आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रीधम् अर्यमणं वरुणगुं सोममश्विना सरस्वती नः सुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिताद्योः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं जिष्ण्याजुवम् तमीशानं जगतस्थसुखस्पतिं धियं जिन्वमवसे हुमहे वयम् पूखानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। बृहदस्वामरुतः वृष्णिमातरः शुभं जावानो विदधे कुजगमयः अग्निजुहामनवः शूरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गे तुष्टुवाग्ंसस्तनूभिर्व्यसे महि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जतरानश्चकराजरसन्तनूनाम् पुत्रासो जत्र पितरो भवन्ति मानो मध्यारीरिखता इर्गन्तोः अदितिर्द्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् तं पत्नीभिरनुगच्छेम देवाः पुत्रैर्भातृभिरुत वा हिरण्यैः नाकं गृह्णानाः सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवः द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु। वरुणमन्त्रः तत्त्वाजामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोध्युरुषगुं समान आयुः प्रमोखिः। प्रतिष्ठापनमन्त्रः मनो ज्योतिर्जुखतामाजस्य बृहस्पतिर्यज्ञमिमं त्वरिष्टं यज्ञगुं समिमं दधातु। विश्वे देवास इह मादयन्तामो प्रतिष्ठ। मार्जनमन्त्रः आपोहिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य वाजयते हनः उषतेरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनयथा च नः। दीपमन्त्रः अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। गणपतिमन्त्रः। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्। आसनमन्त्रो बर्ह्मस्वी समानानामुद्यतामिव सूर्यः इमन्तमभितिष्ठामि यो मा कश्चाभिदासते। पारस्करगृहसूत्रस्य पुरुष एवेदग्ं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वेषानो यदन्येनातिरोहति। पाद्यमन्त्रः एतावानस्य महिमातो ज्यायाश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवे। अर्घ्यमन्त्रो धामन्ते विश्वं भुवनमधिश्रितमन्तः समुद्रे हृदयन्तरायुखि अपामनिखे समिथे ज आभृतस्तमस्याम मधुमन्तन्त ऊर्मिम्। त्रिपादोर्ध्व उदेत्पुरुषः पादोऽस्येह भवत्पुनः ततो विह्वं व्यकरामत्साशनानशने अभि। आचमनीयमन्त्रो इमं मे वरुणश्रुति हवमद्या च मृडय त्वामवस्युराजके। ततो विराडजायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः। स्नानमन्त्रः तस्माद्ज्ञात् सर्वहुतः संवृतं बृहदाज्यम् पशुस्ताञ्चक्रे वायुव्यानारण्याग्राम्याश्च जे। पञ्चामृतस्नानमन्त्रो पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरिता। घृतेन सीता मधुना समज्जतां विश्वैर्देवैरनुमता मरुद्भिः ऊर्जस्वते पयसा पिन्वमानास्मान् सीते पयसाभ्याववृत्स्व। दुग्धस्नानमन्त्रः पयः पृथिव्यां पय ओषधे कुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतेः प्रदिशः सन्तु मह्यम्। दधिस्नानमन्त्रः दधिक्राणो अकारिखं जिष्णुरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयो गुङ्खितारिखद। घृतस्नानमन्त्रो घृतं मिमिक्षे घृतमस्य जोनिर्घृते श्रितो घृतं वस्य धाम अनुक्वदमावहमादयस्व स्वाहा कृतं बृहवभक्षिहव्यम्। घृतं घृतपावानः पिबत वोसां वोसा पावानः पिबतान्तरिक्षस्य हविरसि स्वाहा। दिशः प्रदिश आदिशो विदिश उद्दिशो दिग्भ्यः स्वाहा। मधुस्नानमन्त्रः मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता। मधुमानो वनस्पतिर्मधुमाँ अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। शर्करास्नानमन्त्रः अपागुं रसमुद्वयसगुं सूर्ये सन्तगुं समाहितम् अपागुं रसस्य जोरसस्तम्भो गृह्णामित्तममुपयामग्रहीतोऽसीन्द्राय त्वा जुष्टं गृह्णाम्येखदे जोनिरिन्द्राय त्वा जुष्टतमम्। गन्धोदकस्नानमन्त्रः गन्धर्वस्त्वा विश्वावसुः परिदधातु विश्वस्यारिष्टे यजमानस्य परिधिरस्यग्निरीड ईडितः। उद्वर्तनस्नानमन्त्रः अग्गुंशुनाते अग्गुंशुः पृच्छ्यतां परुखा परुः। गन्धस्ते सोममवतु मदाय रसो अच्युतः। शुद्धोदकस्नानमन्त्रः। शुद्धबालः सर्वशुद्धबालो मणिबालस्त आश्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रुद्रा नभोरूपाः पार्जन्याः। वस्त्रमन्त्रः। सुजातो ज्योतिषा सह शर्म वरुथमा सदस्वः वासो अग्ने विश्वरूपगुं संव्ययस्व विभावसो। तस्मात् ज्ञात् सर्वहुतर्चः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजु तस्माद्ध्वजायत। जुवासुवासा परिवीत आगान् सौश्रेयान् भवति जायमानः। तन्धीरासकवयोन्नयन्ति स्वाध्यो मनसा देवयन्तः। पारास्करगृहसूत्रस्य यज्ञोपवीतमन्त्रो। यज्ञोपवीतं परमपवीतं प्रजापतेजस्सहजं पुरस्तात् आयुषमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेज। यज्ञोपवीतमसि यज्ञस्य त्वा यज्ञोपवीतेनोपनयामि। पारस्करगृहसूत्रस्य तस्मान्तस्वा अजायन्त जेके चोभयादतः गावो हजज्ञिरे तस्मान् जाता अजावयः। गन्धमन्त्रो। त्वां गन्धर्वा अखनंस्त्वामिन्द्रस्त्वा बृहस्पतिः त्वामोखदे सोमो राजा विद्वान्नखमादमुच्यत। तञ्जज्ञं परहिक प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये। अक्षतमन्त्रः। अक्षन्न मे मदन्तः प्रिया अधोखत अस्तोखदस्वभानवो विपरा नविष्ठया मतिजोजानीन्द्रते हरि। पुष्पमन्त्रो। ओषधीः प्रतिमोदध्वं पुष्पवतीः प्रसोवरीः अश्वा इव सजित्वरिर्विरुधः पारयिष्णुः। यत्पुरुषं व्यदधोः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते। दुर्वामन्त्रः। काण्डात् काण्डात् प्ररोहन्ति परुखः परुखस्परि एवानो दुर्वे प्रतनुसहस्रेण शतेन च। सुगन्धिद्रव्यमन्त्रः। अहिरिव भोगैः पर्जेति बाहुञ्जाया हेतिं परिबाधमानः। हस्तग्नो विश्वा वयुनानि विद्वान् पुमान् पुमागुसं परिपातु विश्वतः। धूपमन्त्रो। धूरसि धुर्वधुर्वन्तं धुर्वतं जोष्मान् धुर्वदितं धुर्वजं वयं धुर्वामः। देवानामसि वह्नितमग्ं सस्नितमं पवृतमं जुष्टतमं देवहूतमं। ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरो तदस्य तद्वेषः पद्भ्याग्ं शूद्रो अजायत। दीपमन्त्रो। अग्निर्ज्योतिषा ज्योतिष्मान् रुक्मो वर्चसा वर्चस्वान् सहस्रदा असि सहस्रायत्वा। चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नैवेद्यमन्त्रो। अन्नपतेनस्य नो देहजनमेवस्य सुक्ष्मिणः प्रप्रदातारन्तारिक ऊर्जन्नो धेहि द्विपदे चतुष्पदे। नाभ्या आसीदन्तरिक्षगुं शीर्ष्णुर्द्योः समवर्तत। पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन्। ताम्बूलमन्त्रः। उतस्मास्य द्रवतस्तुरण्यतः पर्णन्नवेरनुवाति प्रगर्धिनः श्येनस्येव रजतो अङ्कसं परिदधिक्राणः सहोर्जातरित्रतः स्वाहा। फलमन्त्रः जाः फलिनिर्जा अफला अभुक्वा जाश्च भुक्विणीः बृहस्पति प्रसोतास्तानो मुञ्चन्त्वग्गुंहसः। दक्षिणामन्त्रो जत्तं जत्पौरादानं जत्पूर्तं जाश्च दक्षिणाः तदग्निर्वैश्वकर्मणः स्वर्देवे खुनो ददत। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत्। सदाधार पृथिवीं द्यामुते मा कस्मै देवाय हविषा विधेम। निराजनमन्त्रः जे देवासो दिव्येकादशस्थ पृथिव्या मध्येकादशस्थ अप्सुक्षितो महिनेकादशस्थ ते देवासो जज्ञमिमं जुखध्वम्। आरात्रिपार्थिवगुं रजः पितुरपरायिधामभिः दिवः सदाग्ंसि बृहते वितिष्ठस आत्वेखं वर्तते तमः। इदग्गुं हविः प्रजननं मे अस्तु दशवीरग्गुं सर्वगणग्स्वस्तये। आत्मशनि प्रजाशनि पशुशनि लोकशन्यभयशनि अग्निं प्रजां बहुलां मे करोतन्नं पयोरेतो अस्मासु धत्त। पुष्पाञ्जलिमन्त्रो गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम। आहमजानि गर्भधमा त्वमजासि गर्भधम्। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्। तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। प्रदक्षिणामन्त्रः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाजदिज्ञं तन्वाना अवध्नन् पुरुषं पशुम्। पुण्याः वाचनमन्त्रः तत्रादौ पृथिवीस्पर्शमन्त्रः भूरसि भूमिरस्य दितिरसि विश्वधाया विश्वस्य भुवनस्य धर्तृ पृथिवीं यच्छ पृथिवीं दृग्गुंह पृथिवीं माहि गुंसेः। धान्यप्रक्षेपणमन्त्रः धान्यमसि धिनो हि देवान् प्राणाय त्वोदानाय त्वाव्यानाय त्वा दीर्घामनुप्रसिद्धिमायुखे धान् देवो वः सविता हिरण्यपाणिः प्रतिगृह्णात्वच्छिद्रेण पाणिना चक्षुषे त्वा महीनां पयोसि। कलशस्थापनमन्त्रः आजिग्रकलशं मह्यात्वा विशन्त्विन्दवः पुनरोर्जा निवर्तस्वसानः सहस्रं दुक्षोरुधारा पयस्वती पुनर्मा विशताद्रैः। जलप्रक्षेपणमन्त्रः वरुणस्योतम्भनमसि वरुणस्य स्कम्भसर्जने स्थो वरुणस्य ऋतसदन्यसि वरुणस्य ऋतसदनमसि वरुणस्य ऋतसदनमासीद। फलमन्त्रः जाः फलिनिर्जा अफला अभुक्वा जाश्च भुक्विणीः बृहस्पति प्रसोतास्तानो मुञ्चन्त्वग्गुंहसः। पंचरत्नमन्त्रः परिवाजपतिः कविरग्निरेहव्यान्यक्रमीत दधद्रत्नानि दासुखे। हिरण्यमन्त्रः हिरण्यगर्भः समवर्तदाग्रे भूतस्य जातः पतिरेक आसीत्। सदाधार पृथिवीं द्यामुते मा कस्मै देवाय हविषा विधेम। गन्धमन्त्रः त्वां गन्धर्वा अखनंस्त्वामिन्द्रस्त्वा बृहस्पतिः। त्वामोखदे सोमो राजा विद्वान्नखमादमुच्यत। ओषधिमन्त्रः जा ओषधीः सोमराज्ञिर्भव्यैः सदविचक्षणाः तासामसित्वमुतमारङ्कामायशग्गो हृदे। मृत्तिकामन्त्रः स्योना पृथिविनो भवान् रक्षरा निवेशनि यच्छानः शर्म सप्रथाः। दुर्वामन्त्रः काण्डात् काण्डात् प्ररोहन्ते परुखः परुखस्परि एवा नो दुर्वे प्रतनुसहस्रेण शतेन च। पञ्चपल्लवमन्त्रः अश्वत्थे वो निखदनं पर्णे वो वसति कृता गोभाजैत्किला सथजत्सनवथ पूरुखम्। धान्यपूर्णमन्त्रः पूर्णादर्भिपरापतस पूर्णा पुनरापत वस्नेव विक्रीणा वह इखमूर्जगुंशतक्रतो। आवाहनमन्त्रः तत्त्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोध्युर्षग्ं समान आयुः प्रमोखिः। पुण्याहवाचनमन्त्रः सविता त्वा सवानाग्सुवदामग्निर्गृहपतीनाग् सोमो वनस्पतीनां बृहस्पतिर्वाच इन्द्रो ज्येष्ठ्याय रुद्रः पशुभ्यो मित्रः सत्यो वरुणो धर्मपतीनां न तद्रक्षागुंसि न पिशाचास्तरन्ति देवानामोजः प्रथमजग्गुञ्छेतद जो विवर्ति दाक्षायणगो हिरण्यगो सदेवे कुकृणुते दीर्घमायोः समनुख्ये कुकृणुते दीर्घमायोः। उच्चाते जातमन्धसो दिवि सद्भूम्या दधे उग्रगुं शर्म महिस्रवः। पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि जातवेदः पुनीहि मा जथे मां वाचं कल्याणी मा वदानि जनेभ्यः। ब्रह्मराजन्याभ्याग्शोद्राय चार्जाय च स्वाय चारणाय च प्रियो देवानां दक्षिणायै दातुरिह भूया समयं मे कामः समृद्ध्यतामुपमादो नमतु। सत्रस्य ऋद्धिरस्य गन्मज्योतिरमृता अभूम दिवं पृथिव्या अधियारुहामा विदाम देवान् सर्ज्योतिः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातम्। ईषणन्निखाणमुम्मयिखाण सर्वलोकं मयिखाण। अथ षोडशमातृका मन्त्रः। तत्रादौ गौरीमन्त्रः। शर्मास्य वधूतग्ं रक्षो वधूता अरातयो द्वितीयास्त्वगस प्रतित्वादितिर्भेतु अद्रिरसि वानस्पत्यो ग्रावासि पृथुनः प्रतित्वा द्वितीयास्तग्वेतु। पद्मामन्त्रः पावकनः सरस्वती वाजेभिर्वाजिनीवति यज्ञं वष्टुधिया वसुः। शचीमन्त्रः निवेशनः सङ्गमनो वसूनां विश्वारूपाभिचष्टे सजीभिः देव इव सविता सत्यधर्मेन्द्रो नतस्थो समरे पथीनाम्। मेधामन्त्रः मेधा मे वरुणो ददातु मेधामग्निः प्रजापतिः मेधामिन्द्रश्च वायुश्च मेधां धाता ददातु मे स्वाहा। सावित्री मन्त्रः। सविता त्वा सवानाग्गुंसुवदामग्निर्गृहपतीनाग्गुं सोमो वनस्पतीनां बृहस्पतिर्वाज इन्द्रो ज्येष्ठ्याय रुद्रः पशुभ्यो मित्रः सत्यो वरुणो धर्मपतीनां। विजया मन्त्रः। प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा। अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन ससत्यस्वकः सुभद्रिकां पीलवासिनीं। जया मन्त्रः। बह्वीनां पिता बहुरस्य पुत्रश्चित्सा क्रीणोति समनावगत्य इखुदिः शङ्काः प्रेतनाश्च सर्वाः पृष्ठे निनद्धो जयति प्रसूतः। देवसेना मन्त्रः। इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः। देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म। स्वधा मन्त्रः। पितृभ्यः स्वधायुभ्यः स्वधा नमः। पितामहेभ्यः स्वधायुभ्यः स्वधा नमः। प्रपितामहेभ्यः स्वधायुभ्यः स्वधा नमः। अक्षन् पितरो मीमदन्त पितरोति त्रिपन्त पितरः पितरः सुन्धध्वम्। स्वाहा मन्त्रः। स्वाहा प्राणेभ्यः साधिपदिकेभ्यः पृथिव्यै स्वाहाग्नये स्वाहा तरिक्षाय स्वाहा वायवे स्वाहा दिवे स्वाहा सूर्याय स्वाहा। मातृमन्त्रः। अनाधृष्टा पुरस्तादग्नेराधिपत्य आयुर्मेधाः पुत्रवते दक्षिणत इन्द्रस्याधिपत्ये प्रजां मेधाः सुखदा पश्चाद्देवस्य सवितुराधिपत्ये चक्षुर्मेधा आश्रुतिरुत्तरतो धातुराधिपत्ये रायस्पोखं मेधाः। विद्रेतिरुपरिष्टाद् बृहस्पतिराधिपत्य ओजो मेधा विश्वाभ्यमानाष्ट्राभ्यस्वायि मनोरसुवासि। लोकमातृमन्त्रः। रयिश्च मे रायश्च मे पुष्टं च मे पुष्टि च मे विभुज मे प्रभुज मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मे नं च मे क्षु च मे जज्ञेन कल्पन्ताम्। धृतिमन्त्रः। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गै तुष्टुवाग्ंसस्तनूभिर्व्यसेमहि देवहितं जदायुः। पुष्टिमन्त्रः। अङ्गान्यात्मन्भिखजा तदस्मिनात्मानमङ्गैः समधात् सरस्वती इन्द्रस्य रूपग्ं शतमानमायुश्चन्द्रेण ज्योतिरमृतं दधानाः। तुष्टिमन्त्रः। जातवेदसे सुनवामसो ममोराति यतो निदाहाति वेदाः स नः वर्षदति दुर्गाणि विश्वानावेव सिन्धोः दुरितात्यग्निः। कुलदेवतामन्त्रः। वसोः पवित्रमसि शतधारं वसोः पवित्रमसि सहस्रधारं देवस्त्वा सविता पुनातु वसोः पवित्रेण शतधारेण सुप्वाकामधुक्ष्यः। अथ नवग्रहमन्त्राः। तत्रादौ सूर्यमन्त्रः। आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेना देवो जाति भुवनानि पश्यन्। चन्द्रमन्त्रः। इमं देवा असवत्नग्ं सुवध्वं महते क्षित्राय महते ज्येष्ठ्याय महते जानराज्यायेन्द्रस्येन्द्रियाय इममुख्यपुत्रममुख्यै पुत्रमस्यै विष एखवोमि राजा सोमोऽस्माकं ब्रह्मणा नाग्गुं राजा। भौममन्त्रः। अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागुरेतागुंसि जिन्वति। बुधमन्त्रः। उद्बुध्यस्वाग्ने प्रतिजागृहि त्वमिष्टा पूर्ते सग्गुं सृजेथामयञ्च अस्मिन् सदस्ते अद्युतरस्मिन् विश्वे देवा यजमानश्च सीदत। बृहस्पतिमन्त्रः। बृहस्पते अतियदर्यो अरेहादिमदिवात् क्रतुमज्जनेखु जद्ये दयच्छवसरेत प्रजा ततदस्मात् द्रविणं धेहि चित्रम्। शुक्रमन्त्रः। अन्नात् परिसुतो रसं ब्रह्मणा व्यविवक्षत्रं पयः सोमं प्रजापतिः ऋतेन सत्यमिन्द्रियं विपानग्गुं शुक्रमन्धस इन्द्रस्येन्द्रियमिदं पयोऽमृतं मधु। शनिश्चरमन्त्रः। शन्नो देवीरविष्ठय आपो भवन्तु पीतये सञ्जोरविस्रवन्तु नः। राहुमन्त्रः। कया नश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्ठया वृता। केतुमन्त्रः। केतुं कृण्वन्न केतवे पेशो मर्जा अपेशसे सम्मुखद्विरजा यथाः। अथ नवग्रहाधिदेवतामन्त्रः। ईश्वरमन्त्रः। त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। उमामन्त्रः। श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातम् ईषणन्निखाणमुम्मयिखाण सर्वलोकं मयिखाण। स्कन्दमन्त्रः। जदक्रन्दः प्रथमं जायमान उद्यन् समुद्राद्दुतवा पुरीखाद श्येनस्य पक्षा हरिणस्य बाहु उपस्तुत्यं महि जातं ते अर्वन्न। विष्णुमन्त्रः। विष्णोराराटमसि विष्णोः स्रप्त्रेस्थो विष्णोः स्योरसि विष्णुध्रुवोऽसि वैष्णवमसि विष्णवे त्वा। ब्रह्मणमन्त्रो। आ ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि जायतां मा राष्ट्रे राजन्यः शूरैघव्योतिव्याधिमहारथो जायतान्दो घृधेनुर्वोढानड्वानासुः सप्तिः पुरन्धिर्जोखा जिष्णुरथेष्ठाः सभेयो जुवास्य यजमानस्य वीरो जायतान्निकामे निकामेन पर्जन्यो बरेखतु फलवत्यो न ओखदयः पच्यन्ताञ्जो गच्छेमो नः कल्पताम्। ब्रह्मज्ञानं प्रथमं पुरस्ताद्दिशिमतः सुरुचोऽव्येन आवह सवज्ञा उपमा अस्य विष्टाः सतश्च जोनिमसतश्च विवः। इन्द्रमन्त्रो। सजोखा इन्द्रसगणो मरुद्भिः सोमं पिब वृत्रः शूरविद्वान् जहि शत्रुं रपमृधो नुदस्वाथा भयं कृणोहि विश्वतो नः। त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं शूरमिन्द्रम् वयामि शक्रं पुरोः त्वमिन्द्रगुं स्वस्ति नो मघवाधात्विन्द्रः। जममन्त्रः। जमायत्वा मोखायत्वा सूर्यस्य त्वा तपसे देवस्त्वा सविता मध्वा नक्तो पृथिव्याः सग्स्पृशस्वाहि अर्चिरसि शोचिरसि तपोसि। कालमन्त्रः। कारेखिरसि समुद्रस्य त्वा क्षित्या उन्नयामि समापो अद्भिरग्मत समोखधिभिरोखधिः। चित्रगुप्तमन्त्रः। चित्रावसो स्वस्ति ते पारमशीय। अथ प्रत्यधिदेवतामन्त्रः। तत्रादौ अग्निमन्त्रः। अग्नेन्दूतं पुरो दधे हव्यवाहमुपब्रुवे देवां आसादयादिह। अपांस्थापनमन्त्रः। अप्स्वन्तरमृतमप्सु भेखजमपामुतं प्रस्थिखस्वा भवत वाजिनः। देवीरापोजो व ऊर्मिः प्रतुर्तिः ककुन्मान्वाजसास्तेनायं वाजग्मुसेत। पृथिवीमन्त्रः। स्योना पृथिविनो भवान् रक्षरा निवेशनि जच्छानः शर्म सप्रथाः। विष्णुमन्त्रः। इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पाग्मुसुरे स्वाहा। इन्द्रमन्त्रः। त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवग्गुं शूरमिन्द्रम् वयामि शक्रं पुरोहोतमिन्द्रगुस्वस्ति नो मघवाधात्विन्द्रः। इन्द्राणि मन्त्रः। अदितिरास्नासीन्द्राण्या उष्णीखः पूखासि घर्मा यदिख्व। प्रजापतिमन्त्रः। प्रजापतेन त्वदेतान्यन्यो विश्वारूपाणि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्गुं श्याम पतयोरयिनाम्। सर्पमन्त्रः। नमोऽस्तु सर्पेभ्यो ये के च पृथिवीमनु ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः। ब्रह्मणो मन्त्रः। ब्रह्मज्ञानं प्रथमं पुरस्ताद्दिशीमतः सुरुचोऽब्बेन आवह संज्ञा उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवः। अथ गणेशादि पञ्चदेवतामन्त्रः। तत्रादौ गणपतिमन्त्रः। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम। आहमजानि गर्भधमा त्वमजासि गर्भधम। दुर्गामन्त्रः। अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सस्त्यस्वकः सुभद्रिकां काम्पीलवासिनीम्। वायुमन्त्रः। वातो वा मनो वा गन्धर्वाः सप्तविंशतिः ते अग्रे स्वमयुजंस्ते अस्मिन् जवमाददुः। आकाशमन्त्रो। ऊर्ध्वा अस्य समिधो भवन्त्यूर्धा शुक्राशोचिगुंख्यगणेः द्युम्नमासु प्रत्येकस्य सूनोः। घृतं घृतवावानः पिबत वसां वसावानः पिबतान्तरिक्षस्य हविरसि स्वाहा। दिशः प्रदिश आदिशो विदिश उद्दिशो दिग्भ्यः स्वाहा। अश्विनीकुमारमन्त्रः। जावाङ्कसा मधुमत्यश्विनासो नृतावति तया यज्ञं मिमिक्षताम्। वास्तोस्पतिमन्त्रः। ॐ वास्तोस्पते प्रतिजानियस्मान् स्वावेशो अनमीवो भवानः जत्वेमहे प्रतितन्नो जुगस्वसन्नो भवद्विपदे संचतुष्पदे। चित्राधिपतिमन्त्रः। नहि स्वसमविदन्नन्यमस्माद्वैश्वानरात्पुर एतारमग्नेः एमे नमवृधन्नमृता अमर्त्यं वैश्वानरं क्षैत्रजित्या यदेवाः। अथ दिक्पालमन्त्रः। तत्रादौ इन्द्रमन्त्रः। त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं शूरमिन्द्रम् वयामि शक्रं पुरोहोतमिन्द्रगुं स्वस्ति नो मघवाधात्विन्द्रः। अग्निमन्त्रः। त्वन्नो अग्ने तव देव पायुर्भिर्मघो नो रक्षतन्वश्च वन्द्य त्रातातोकस्य तनये गवामस्यसि मे खग्गो रक्षमाणस्तव भ्रते। जममन्त्रः असि जमो असि आदित्यो अर्वन्नसि त्रितो गुह्येन व्रतेन असि सोमेन समया विपृक्त आहुस्ते त्रीणि दिवि बन्धनानि। हरिः ओम्।